टीं त्रयी यूट्यूब् चानल् प्रति स्वागतम्। शास्त्रीयेषु पारिभाषिकपदेषु त्रयी इति शब्दः अन्यतमः। त्रयी शब्दः वेदार्थकः वर्तते। अमरकोशे एवं श्रूयते: स्त्रियां मृक्सामयजुषी इति वेदास्त्रजस्त्रयी इति। तथा हि ऋचां यजुषां साम्नाञ्च समूहः त्रयी इति शब्देन व्यवह्रियते। अत्र केषाञ्चन प्रश्नः स्यात्। वेदास्तु चत्वारः इति श्रूयन्ते खलु? ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति। तत्कथम्? एकः एव वेदः गणनायां परित्यज्यते। त्रयः एव सन्ति चेत् किमर्थं चत्वारो वेदाः इत्युच्यते इत्यादयः संशयाः प्रायशः भवेयुः। अतः सः अंशः अत्र स्पष्टीक्रियते। त्रयी इत्यत्र त्रयाणां वेदवाक्यस्वरूपाणां समूहः विवक्षितः अस्ति। अर्थात् ऋक्, यजुः, साम एतेषां समूहे ऋचः नाम नियताक्षरपादावसानाः गायत्र्यादिच्छन्दोविशिष्टाः मन्त्राः विवक्षिताः। अर्थात् पादेन अर्थेन च उपेताः वृत्तबद्धाः मन्त्राः इति ज्ञातव्यम्। यजूंषि नाम अनियताक्षरपादावसानानि वाक्यरूपाणि यत्र छन्दोविशेषः न भवति। साम नाम पाञ्चभक्तिकं साप्तभक्तिकं च स्तोभादिगीतिविशिष्टम्। एवं त्रिविधाः मन्त्राः त्रयी इत्यनेन विवक्षिताः सन्ति। वेदस्य वाक्येषु एतेषु अन्यतमं स्वरूपमेव भवति इत्यतः वेदः त्रयी इति शब्देन व्यवह्रियते। किन्तु चत्वारो वेदाः इति यद्वयं शृण्मः तत्र वेदानां विषयाणाम् आधारेण यः विभागः कृतः वर्तते सः विवक्षितः अस्ति। अर्थात् पूर्वम् उक्तेषु मन्त्रेषु येषां मन्त्राणां विषयः शस्त्रं भवति, देवताविषयकबोधश्च तादृशाणां मन्त्राणां समूहः ऋग्वेदः इत्यनेन रूपेण विभक्तः अस्ति। अत्र शस्त्रं नाम गानरहितदेवस्तुतिपरकः मन्त्रः इति ज्ञातव्यम्। एवमेव येषां मन्त्राणाम् अर्थः इज्या इति भवति, अर्थात् क्रतुसम्बन्धः यज्ञसम्बन्धः वा येषां मन्त्राणां भवति तेषां मन्त्राणां समूहः यजुर्वेदः इति विभागे अन्तर्भवति। येषां मन्त्राणां विषयः स्तुतिः इति भवति सा च देवादिविषयिणी स्यात् तादृशाणां मन्त्राणां समूहः सामवेदः इत्युच्यते। अर्थात् गीतिप्रधानः स्वरविशिष्टः वेदभागः सः भवति। येषां वाक्यानां विषयः इह संसारे सुखसमृद्ध्यर्थं विविधाः उपायाः आध्यात्मिकाः आधिभौतिकाः आधिदैवतविषयाश्च भवन्ति तेषां वाक्यानां समूहः अथर्ववेदः इत्युच्यते। चतुर्षु अपि वेदेषु ऋक् यजुस्सामात्मकाः मन्त्रविशेषाः भवन्त्येव। तथापि तत्र तत्र वेदे तादृक्स्वरूपाणां मन्त्राणाम् आधिक्येन वर्तमानत्वात् तन्नाम्ना सः वेदविभागः आख्यायते। अतः त्रयी इत्यनेन त्रयाणां वेदवाक्यस्वरूपाणां ग्रहणं कर्तव्यं। चतुर्वेदाः इत्यत्र तु विषयाधारेण विभक्तानां चतुर्णां वेदसमूहानामेव ग्रहणं करणीयम् इति अनयोः विवेकः अस्मिन् चित्रणे प्रदर्शितः। धन्यवादाः।